चरकसंहिता विमानस्थानम् अष्टमोऽध्यायः रोगभिषग्जितीयविमानम्। अथातो रोगभिषग्जितीयं विमानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इमानि खलु तावदिह कानिचित् प्रकरणानि भिषजाय ज्ञानार्थमुपदेक्ष्यामः। ज्ञानपूर्वकं हि कर्मणां समारम्भं प्रशंसन्ति कुशलाः। ज्ञात्वा हि कारणकरणकार्ययोनि कार्यकार्यफलानुबन्ध देशकालप्रवृत्त्युपायान् सम्यगभिनिर्वर्तमानः कार्याभिनिर्वृत्ताविष्टफलानुबन्धं कार्यमभिनिर्वर्तयति अनतिमहता यत्नेन कर्ता। तत्र कारणं नाम तद् यत् करोति स एव हेतुः स कर्ता। करणं पुनस्तद् यदुपकरणायोपकल्पते कर्तुः कार्याभिनिर्वृत्तौ प्रयतमानस्य। कार्ययोनिस्तु सा या विक्रियमाणा कार्यत्वमापद्यते। कार्यन्तु तद्यस्याभिनिर्वृत्तिमभिसन्धाय कर्ता प्रवर्तते। कार्यफलं पुनस्तद् यत्प्रयोजना कार्याभिनिर्वृत्तिरिष्यते। अनुबन्धः खलु स यः कर्तारमवश्यमनुबध्नाति। कार्यादुत्तरकालं कार्यनिमित्तः शुभो वाप्यशुभो भावः देशस्त्वधिष्ठानं। कालः पुनः परिणामः प्रवृत्तिस्तु खलु चेष्टा कार्यार्था। सैव क्रिया कर्म यत्नः कार्यसमारम्भश्च। उपायः पुनस्त्रयाणां कारणादीनां सौष्ठवमभिविधानै च सम्यक् कार्यकार्यफलानुबन्धवर्जानां कार्याणामभिनिर्वर्तक इत्यतस्तूपायः। कृतेनोपायार्थोऽस्ति न च विद्यते तदात्वे। कृताच्चोत्तरकालं फलं फलाच्चानुबन्ध इति। एतद्दशविधमग्रे परीक्ष्यं ततोऽनन्तरं कार्यार्था प्रवृत्तिरिष्टा। तस्माद्भिषक् कार्यै चिकीर्षुः प्राक् कार्यसमारम्भात् परीक्षया केवलं परीक्ष्यं परीक्ष्य कर्म समारभेत कर्तुम्। तत्र चेद्भिषगभिषग् वा भिषजै कश्चिदेवं खलु पृच्छेद्। वमनविरेचन आस्थापनानुवासनशिरोविरेचनानि प्रयोक्तुकामेन भिषजा कतिविधया परीक्षया कतिविधमेव परीक्ष्यं। कश्चात्र परीक्ष्यविशेषः कथं च परीक्षितव्यः किं प्रयोजना च परीक्षा। क्व च वमनादीनां प्रवृत्तिः क्व च निवृत्तिः। प्रवृत्तिनिवृत्तिलक्षणसंयोगे च किन्नैष्ठिकं कानि च वमनादीनां भेषजद्रव्याण्युपयोगं गच्छन्तीति। स एवं पृष्टो यदि मोहयितुमिच्छेत् ब्रूयादेनं। बहुविधा हि परीक्षा तथा परीक्षविधिभेदः। कतमेन विधिभेदप्रकृत्यन्तरेण भिन्नया परीक्षया केन वा विधिभेदप्रकृत्यन्तरेण परीक्ष्यस्य भिन्नस्य भेदाग्रं भवान् पृच्छति आख्यायमानम्। नेदानीं भवतोऽन्येन विधिभेदप्रकृत्यन्तरेण भिन्नया परीक्षयान्येन वा विधिभेदप्रकृत्यन्तरेण परीक्ष्यस्य भिन्नस्याभिलषितमर्थं श्रोतुमहमन्येन परीक्षाविधिभेदेन अन्येन वा विधिभेदप्रकृत्यन्तरेण परीक्ष्यं भित्वान्यथा चक्षाण इच्छां पूरयेयमिति। स यदुत्तरं ब्रूयात् तत् समीक्षोत्तरं वाच्यं स्याद्यथोक्तै च प्रतिवचनविधिमवेक्ष्य। सम्यक् यदि तु ब्रूयान्न चैनं मोहयितुमिच्छेत्। प्राप्तं तु वचनकालं मन्येत काममस्मै ब्रूयादाप्तमेव निखिलेन। द्विविधा तु खलु परीक्षा ज्ञानवतां प्रत्यक्षम् अनुमानै च। एतद्धि द्वयमुपदेशश्च परीक्षा स्यात्। एवमेषा द्विविधा परीक्षा त्रिविधा वा सहोपदेशेन। दशविधं तु परीक्ष्यं कारणादि यदुक्तमग्रे तदिह भिषगादिषु संसार्य सन्दर्शयिष्यामः। इह कार्यप्राप्तौ कारणं भिषक् करणं पुनर्भेषजं कार्ययोनिर्धातुवैषम्यं कार्यं धातुसाम्यं कार्यफलं सुखावाप्तिः
अनुबन्धः खल्वायुः देशो भूमिरातुरश्च कालः पुनः संवत्सरश्चातुरावस्था च प्रवृत्तिः प्रतिकर्मसमारम्भः उपायस्तु विषगादीनां सौष्ठवमभिविधानै च सम्यक् इहाप्यस्योपायस्य विषयः पूर्वेणैवोपायविशेषेण व्याख्यातः इति कारणादीनि दशसु विषगादिषु संसार्य सन्दर्शितानि तथैवानुपूर्व्यैतद्दशविधं परीक्ष्यमुक्तै च तस्य यो यो विशेषो यथा यथा च परीक्षितव्यः स तथा तथा व्याख्यास्यते। कारणं भिषगित्युक्तमग्रे तस्य परीक्षा भिषङ् नाम यो भिषज्यति यः सूत्रार्थप्रयोगकुशलः यस्य चायुः सर्वथा विदितं यथावत् स च सर्वधातुसाम्यै चिकीर्षन्नात्मानमेवमादितः परीक्षेत गुणिषु गुणतः कार्याभिनिर्वृत्तिं पश्यन् कच्चिदहमस्य कार्यस्य अभिनिर्वर्तने समर्थो न वा इति तत्रेमे भिषग्गुणा यैरुपपन्नो भिषग्धातुसाम्याभिनिर्वर्तने समर्थो भवति तद्यथा पर्यवदातश्रुतता परिदृष्टकर्मता दाक्ष्यं शौचं जितहस्तता उपकरणवत्ता सर्वेन्द्रियोपपन्नता प्रकृतिज्ञता प्रतिपत्तिज्ञाता चेति करणं पुनर्भेषजं भेषजन्नाम तद्यदुपकरणायोपकल्पते भिषजो धातुसाम्याभिनिर्वृत्तौ प्रयतमानस्य विशेषतश्चोपायान्तेभ्यः तद्विविधं व्यपाश्रयभेदात् दैवव्यपाश्रयै युक्तिव्यपाश्रयै चेति तत्र दैवव्यपाश्रयं मन्त्रौषधिमणिमङ्गलबल्युपहार होमनियमप्रायश्चित्तोपवास स्वस्त्ययनप्रणिपातगमनादि युक्तिव्यपाश्रयं संशोधनोपशमने चेष्टाश्च दृष्टफलाः एतच्चैव भेषजमङ्गभेदादपि द्विविधं द्रव्यभूतमः अद्रव्यभूतं च तत्र यदद्रव्यभूतं तदुपायाभिप्लुतम् उपायो नाम भयदर्शनविस्मापनविस्मारण क्षोभणहर्षण भर्त्सनवधबन्धस्वप्नसंवाहनादिरमूर्तो भावविशेषो यथोक्ताः सिद्ध्युपायाश्चोपायाभिप्लुता इति यत्तु द्रव्यभूतं तद्वमनादिषु योगमुपैति तस्यापीयं परीक्षा इदमेवं प्रकृत्यैव गुणमेवं प्रभावमस्मिन् देशे जातम् अस्मिन् ऋतावेवं गृहीतम् एवं निहितमेवमुपस्कृतमनया च मात्रया युक्तमस्मिन् व्याधावेवं विधस्य पुरुषस्यैव तावन्तं दोषमपकर्षति उपशमयति वा यदन्यदपि चैवं विधं भेषजं भवेत् तच्चानेन विशेषेण युक्तमिति कार्ययोनिर्धातुवैषम्यं तस्य लक्षणं विकारागमः परीक्षात्वस्य विकारप्रकृतेश्चैवोनातिरिक्तलिङ्गविशेषावेक्षणं विकारस्य च साध्यासाध्यमृदुदारुणलिङ्गविशेषावेक्षणमिति कार्यं धातुसाम्यं तस्य लक्षणं विकारोपशमः परीक्षात्वस्य ऋगुपशमनं स्वरवर्णयोगः शरीरोपचयः बलवृद्धिः अभ्यवहार्याभिलाषः रुचिराहारकाले अभ्यवहृतस्य चाहारस्य काले सम्यक् जरणं निद्रालाभो यथाकालं वैकारिणाय च स्वप्नानामदर्शनं सुखेन च प्रतिबोधनं वातमूत्रपुरीषरेतसां मुक्तिः सर्वाकारैर्मनोबुद्धीन्द्रियाणां चाव्यापत्तिरिति कार्यफलं सुखावाप्तिः तस्य लक्षणं मनोबुद्धीन्द्रियशरीरतुष्टिः अनुबन्धस्तु खल्वायुः तस्य लक्षणं प्राणैः सह संयोगः देशस्तु भूमिरातुरश्च तत्र भूमिपरीक्षा आतुरपरिज्ञानहेतोर्वा स्यादौषधपरिज्ञानहेतोर्वा तत्र तावदीयमातुरपरिज्ञानहेतोः तद्यथा अयं कस्मिन् भूमिदेशे जातः संवृद्धो व्याधितो वा तस्मिंश्च भूमिदेशे मनुष्याणामिदमाहारजातम् इदं विहारजातम् इदमाचारजातम्
एतावच्च बलम् एवंविधं सत्वम् एवंविधं सात्म्यम् एवंविधो दोषः भक्तिरियम् इमे व्याधयः हितमिदम् अहितमिदमिति प्रायो ग्रहणेन। औषधपरिज्ञानहेतोस्तु कल्पेषु भूमिपरीक्षा वक्ष्यते। आतुरस्तु खलु कार्यदेशः तस्य परीक्षा आयुषः प्रमाणज्ञानहेतोर्वा स्याद् बलदोषप्रमाणज्ञानहेतोर्वा। तत्र तावदीयं बलदोषप्रमाणज्ञानहेतोः दोषप्रमाणानुरूपो हि भेषजप्रमाणविकल्पो बलप्रमाणविशेषापेक्षो भवति। सहसा हि अतिबलमौषधमपरीक्षकप्रयुक्तमल्पबलमातुरमतिपातयेत् न हि अतिबलान्याग्नेयवायवीयान्यौषधान्यग्निक्षारशस्त्रकर्माणि वा शक्यन्तेऽल्पबलैः सोढुम्। असह्यातितीक्ष्णवेगत्वाद्हितानि सद्यः प्राणहराणि स्युः। एतच्चैव कारणमपेक्षमाणा हीनबलमातुरमविषादकरैर्मृदुसुकुमारप्रायैरुत्तरोत्तर गुरुभिरविभ्रमैरनात्ययिकैश्चोपचरन्त्यौषधैः विशेषतश्च नारीः ता हि अनवस्थितमृदुविवृतविक्लवहृदयाः प्रायः सुकुमार्योबलाः परसंस्तभ्याश्च। तथा बलवति बलवद्व्याधिपरिगते स्वल्पबलमौषधमपरीक्षकप्रयुक्तमसाधकमेव भवति। तस्मादातुरं परीक्षेत प्रकृतितश्च विकृतितश्च सारतश्च संहननतश्च प्रमाणतश्च सात्म्यतश्च सत्वतश्च आहारशक्तितश्च व्यायामशक्तितश्च वयस्तश्चेति बलप्रमाणविशेषग्रहणहेतोः। तत्र प्रकृत्यादीन् भावान् अनुव्याख्यास्यामः। तद्यथा शुक्रशोणितप्रकृतिं कालगर्भाशयप्रकृतिम् आतुराहारविहारप्रकृतिं महाभूतविकारप्रकृती च गर्भशरीरमपेक्षते। एतानि हि येन येन दोषेण अधिकेन एकेन अनेकेन वा समनुबध्यन्ते तेन तेन दोषेण गर्भोऽनुबध्यते। ततः सा दोषप्रकृतिरुच्यते मनुष्याणां गर्भादिप्रवृत्ता। तस्मात् श्लेष्मलाः प्रकृत्या केचित् पित्तलाः केचित् वातलाः केचित् संसृष्टाः केचित् समधातवः केचित् भवन्ति। तेषां हि लक्षणानि व्याख्यास्यामः। श्लेष्मा हि स्निग्धश्लक्ष्ण मृदुमधुर सारसान्द्रमन्द स्तिमितगुरुशीतविज्जलाच्छः। तस्य स्नेहात् श्लेष्मलाः स्निग्धाङ्गाः श्लक्ष्णत्वात् श्लक्ष्णाङ्गाः मृदुत्वात् दृष्टिसुखसुकुमारावदातगात्राः माधुर्यात् प्रभूतशुक्रव्यवायापत्याः सारत्वात् सारसंहतस्थिरशरीराः सान्द्रत्वादुपचितपरिपूर्णसर्वाङ्गाः मन्दत्वान्मन्दचेष्टाहारव्याहाराः स्थैमित्यादशीघ्रारम्भक्षोभविकाराः गुरुत्वात् साराधिष्ठितावस्थितगतयः शैत्यादल्पक्षुतृष्णासन्तापस्वेददोषाः विज्जलत्वात् सुश्लिष्टसारसन्धिबन्धनाः तथाच्छत्वात् प्रसन्नदर्शनाननाः प्रसन्नस्निग्धवर्णस्वराश्च भवन्ति। त एवं गुणयोगात् श्लेष्मला बलवन्तो वसुमन्तो विद्यावन्त ओजस्विनः शान्ता आयुष्मन्तश्च भवन्ति। पित्तमुष्णं तीक्ष्णं द्रवं विस्रमम्लं कटुकं च तस्यौष्ण्यात् पित्तला भवन्ति उष्णासहा उष्णमुखाः सुकुमारावदातगात्राः प्रभूतविप्लुव्यङ्गतिलपीडकाः क्षुत्पिपासावन्तः क्षिप्रवलीपलितखालित्यदोषाः प्रायो मृद्वल्पकपिलश्मश्रुलोमकेशाश्च तैक्ष्ण्यात् तीक्ष्णपराक्रमाः तीक्ष्णाग्नयः प्रभूताशनपानाः क्लेशासहिष्णवो दन्दशूकाः द्रवत्वाच्छिथिलमृदुसन्धिमांसाः प्रभूतसृष्टस्वेदमूत्रपुरीषाश्च विस्रत्वात् प्रभूतपूतिकक्षास्य शिरः शरीरगन्धाः
कट्वं लत्वादल्पशुक्रव्यवायापत्याः त एवं गुणयोगात् पित्तला मध्यबला मध्यायुषो मध्यज्ञानविज्ञानवित्तोपकरणवन्तश्च भवन्ति। वातस्तु रूक्षलघुचलबहुशीघ्रशीतपरुषविशदः तस्य रौक्ष्याद्वातला रूक्षापचिताल्पशरीराः प्रततरूक्षक्षामसन्नसक्तजर्जरस्वरा जागरूकाश्च भवन्ति। लघुत्वाल्लघुचपलगतिचेष्टाहारव्याहाराः चलत्वादनवस्थितसन्ध्यक्षिभ्रूहन्वोष्ठ जिह्वाशिरः स्कन्धपाणिपादाः बहुत्वाद् बहुप्रलापकण्डरासिराप्रतानाः शीघ्रत्वात् शीघ्रसमारम्भक्षोभविकाराः शीघ्रत्रासरागविरागाः श्रुतग्राहिणोऽल्पस्मृतयश्च शैत्याच्छीतासहिष्णवः प्रततशीतकोद्वेपकस्तम्भाः पारुष्यात् परुषकेशश्मश्रुरोमनखदशनवदनपाणिपादाः वैशद्यात् स्फुटिताङ्गावयवाः सततसन्धिशब्दगामिनश्च भवन्ति। त एवं गुणयोगाद् वातलाः प्रायेणाल्पबलाश्चाल्पायुषश्चाल्पापत्याश्चाल्पसाधनाश्चाल्पधनाश्च भवन्ति। संसर्गात् संसृष्टलक्षणाः सर्वगुणसमुदितास्तु समधातवः इत्येवं प्रकृतितः परीक्षेत। विकृतितश्चेति विकृतिरुच्यते विकारः। तत्र विकारं हेतुदोषदूष्य प्रकृतिदेशकालबलविशेषैर्लिङ्गतश्च परीक्षेत। न ह्यन्तरेण हेत्वादीनां बलविशेषं व्याधिबलविशेषोपलब्धिः। यस्य हि व्याधेर्दोषदूष्यप्रकृतिदेशकालबलसाम्यं भवति महच्च हेतुलिङ्गबलं स व्याधिर्बलवान् भवति तद्विपर्ययाच्चाल्पबलः। मध्यबलस्तु दोषदूष्यादीनाम् अन्यतमसामान्याद् हेतुलिङ्गमध्यबलत्वाच्चोपलभ्यते। सारतश्चेति साराण्यष्टौ पुरुषाणां बलमानविशेषज्ञानार्थमुपदिश्यन्ते। तद्यथा त्वग्रक्तमांसमेदोऽस्थिमज्जशुक्रसत्त्वानीति। तत्र स्निग्धश्लक्ष्णमृदुप्रसन्न सूक्ष्माल्पगम्भीरसुकुमारलोमा सप्रभेव च त्वक्साराणाम्। सा सारता सुखसौभाग्यैश्वर्योपभोग बुद्धिविद्यारोग्यप्रहर्षणान्यायुष्यत्वं चाचष्टे। कर्णाक्षिमुखजिह्वा नासौष्ठ पाणिपादतलनखललाटमेहनं स्निग्धरक्तवर्णं श्रीमद्भ्राजिष्णुरक्तसाराणाम्। सा सारता सुखमुद्धतां मेधां मनस्वित्वं सौकुमार्यमनतिबलमक्लेशसहिष्णुत्वम् उष्णासहिष्णुत्वं चाचष्टे। शङ्खललाटकृकाटिकाक्षिगण्ड हनुग्रीवा स्कन्धोदरकक्षवक्षः पाणिपादसन्धयः स्थिरगुरुशुभमांसोपचिता मांससाराणाम्। सा सारता क्षमान् धृतिमलौल्यं वित्तं विद्यां सुखमार्जवमारोग्यं बलमायुश्च दीर्घमाचष्टे। वर्णस्वरनेत्रकेशलोमनखदन्तौष्ठमूत्रपुरीषेषु विशेषतः स्नेहो मेधः साराणाम्। सा सारता वित्तैश्वर्यसुखोपभोगप्रदानान्यार्जवं सुकुमारोपचारतां चाचष्टे। पार्ष्णिगुल्फजान्वरत्निजतृचिबुकशिरः पर्वस्थूलाः स्थूलास्थिनखदन्ताश्चास्थिसाराः। ते महोत्साहाः क्रियावन्तः क्लेशसहाः सारस्थिरशरीरा भवन्त्यायुष्मन्तश्च। मृद्वङ्गा बलवन्तः स्निग्धवर्णस्वराः स्थूलदीर्घवृत्तसन्धयश्च मज्जसाराः। ते दीर्घायुषो बलवन्तः श्रुतवित्तविज्ञानापत्यसम्मानभाजश्च भवन्ति। सौम्याः सौम्यप्रेक्षिणः क्षीरपूर्णलोचना इव प्रहर्षबहुलाः स्निग्धवृत्तसारसमसंहतशिखरदशनाः प्रसन्नस्निग्धवर्णस्वरा भ्राजिष्णवो महास्फिचश्च शुक्रसाराः। ते स्त्रीप्रियोपभोगा बलवन्तः
सुखैश्वर्यारोग्यवित्तसम्मानापत्यभाजश्च भवन्ति। स्मृतिमन्तो भक्तिमन्तः कृतज्ञाः प्राज्ञाः शुचयो महोत्साहा दक्षा धीराः समरविक्रान्तयोधिनस्त्यक्तविषादाः सुव्यवस्थितगतिगम्भीरबुद्धिचेष्टाः कल्याणाभिनिवेशिनश्च सत्त्वसाराः। तेषां स्वलक्षणैरेव गुणा व्याख्याताः। तत्र सर्वैः सारैरुपेताः पुरुषा भवन्त्यतिबलाः परमसुखयुक्ताः क्लेशसहाः सर्वारम्भेष्वात्मनि जातप्रत्ययाः कल्याणाभिनिवेशिनः स्थिरसमाहितशरीराः सुसमाहितगतयः सानुनादस्निग्धगम्भीरमहास्वराः सुखैश्वर्यवित्तोपभोगसम्मानभाजो मन्दजरसो मन्दविकाराः प्रायस्तुल्यगुणविस्तीर्णापत्याश्चिरजीविनश्च अतो विपरीतास्त्वसाराः। मध्यानां मध्यैः सारविशेषैर्गुणविशेषा व्याख्याता भवन्ति। इति साराण्यष्टौ पुरुषाणां बलप्रमाणविशेषज्ञानार्थमुपदिष्टानि भवन्ति। कथन्नु शरीरमात्रदर्शनादेव भिषङ्मुह्येदयमुपचितत्वाद् बलवान् अयमल्पबलः कृशत्वात् महाबलोऽयं महाशरीरत्वात् अयमल्पशरीरत्वादल्पबल इति। दृश्यन्ते हि अल्पशरीराः कृशाश्चैके बलवन्तः तत्र पिपीलिकाभारहरणवत् सिद्धिः अतश्च सारतः परीक्षेत इति उक्तम्। संहननतश्चेति संहननं संहतिः संयोजनमित्येकोऽर्थः। तत्र समसुविभक्तास्थि सुबद्धसन्धि सुनिविष्टमांसशोणितं सुसंहतं शरीरमित्युच्यते। तत्र सुसंहतशरीराः पुरुषा बलवन्तः विपर्ययेणाल्पबलाः मध्यत्वात् संहननस्य मध्यबला भवन्ति। प्रमाणतश्चेति शरीरप्रमाणं पुनर्यथा स्वेनाङ्गुलिप्रमाणेनोपदेक्ष्यते उत्सेधविस्तारायामैर्यथाक्रमम्। तत्र पादौ 4-6-14 जङ्घे त्वष्टादशाङ्गुले 16 च जानुनी 4 16 30 षडङ्गुलदीर्घौ वृषणावष्टावङ्गुलपरिणाहौ शेफः षडङ्गुलदीर्घं पञ्चाङ्गुलपरिणाहं 12 भगः 16 कटी 10 बस्तिशिरः 10 12 10 12 पार्श्वे 12 स्तनान्तरं 2 स्तनपर्यन्तं 24 12 हृदयं 8 स्कन्धौ 6 16 प्रबाहु 15 प्रपाणि हस्तौ 12 कक्षावष्टाङ्गुलौ त्रिकं 12 18 पृष्ठं 4 22 शिरोधरा 12 24 माननं 5 चिबुकौष्ठकर्णाक्षिमध्यनासिका ललाटै 4 16 शिरः इति पृथक्त्वेनाङ्गावयवानां मानमुक्तं। केवलं पुनः शरीरमङ्गुलिपर्वाणि 84 तदायामविस्तारसमं समुच्यते। तत्रायुर्बलमोजः सुखमैश्वर्यं वित्तमिष्टाश्चापरे भावा भवन्त्यायत्ताः प्रमाणवति शरीरे विपर्ययस्त्वतो हीनेऽधिके वा। सात्म्यतश्चेति सात्म्यन्नाम तद्यत् सातत्येनोपसेव्यमानमुपशेते। तत्र ये घृतक्षीरतैलमांसरससात्म्याः सर्वरससात्म्याश्च ते बलवन्तः क्लेशसहाश्चिरजीविनश्च भवन्ति। रूक्षसात्म्याः पुनरेकरससात्म्याश्च ये ते प्रायेणाल्पबला अल्पक्लेशसः
अल्पायुषोऽल्पसाधनाश्च भवन्ति। व्यामिश्रसात्म्यास्तु ये ते मध्यबलाः सात्म्यनिमित्ततो भवन्ति। सत्त्वतश्चेति सत्त्वमुच्यते मनः, तच्छरीरस्य तन्त्रकमात्मसंयोगात्। तत्त्रिविधं बलभेदेन प्रवरं मध्यम् अवरै चेति। अतश्च प्रवरमध्यावरसत्त्वाः पुरुषा भवन्ति। तत्र प्रवरसत्त्वाः सत्त्वसारास्ते सारेषूपदिष्टाः। स्वल्पशरीरा ह्यपि ते निजागन्तुनिमित्तासु महतीष्वपि पीडास्वव्यथा दृश्यन्ते सत्त्वगुणवैशेष्यात्। मध्यसत्त्वास्त्वपरानात्मन्युपनिधाय संस्तम्भयन्त्यात्मनात्मानं परैर्वापि संस्तभ्यन्ते। हीनसत्त्वास्तु नात्मना नापि परैः सत्त्वबलं प्रति शक्यन्ते उपस्तम्भयितुं। महाशरीरा ह्यपि ते स्वल्पानामपि वेदनानामसहा दृश्यन्ते। सन्निहितभयशोकलोभमोहमाना रौद्रभैरवद्विष्टबीभत्स विकृतसङ्कथास्वपि च पशुपुरुषमांसशोणितानि चावेक्ष्य विषादवैवर्ण्यमूर्च्छोन्माद भ्रमप्रपतनानामन्यतममाप्नुवन्त्यथवा मरणमिति। आहारशक्तितश्चेति आहारशक्तिरभ्यवहरणशक्त्या जरणशक्तया च परीक्षा। बलायुषि हि आहारायत्ते। व्यायामशक्तितश्चेति व्यायामशक्तिरपि कर्मशक्त्या परीक्षा। कर्मशक्त्या हि अनुमीयते बलत्रैविध्यम्। वयस्तश्चेति कालप्रमाणविशेषापेक्षिणी हि शरीरावस्था वयोभिधीयते। तद्वयो यथा स्थूलभेदेन त्रिविधं बालं मध्यं जीर्णमिति। तत्र बालमपरिपक्वधातुमजातव्यञ्जनं सुकुमारमक्लेशसहमसम्पूर्णबलं श्लेष्मधातुप्रायमाषोडशवर्षं विवर्धमानधातुगुणं पुनः प्रायेणानवस्थितसत्त्वमात्रिंशद्वर्षमुपदिष्टं। मध्यं पुनः समत्वागतबलवीर्यपौरुषपराक्रमग्रहणधारण स्मरणवचनविज्ञानसर्वधातुगुणं बलस्थितमवस्थितसत्त्वमविशीर्यमाणधातुगुणं पित्तधातुप्रायमाषष्टिवर्षमुपदिष्टम्। अतः परं हीयमानधात्विन्द्रियबलवीर्यपौरुषपराक्रमग्रहणधारणस्मरणवचनविज्ञानं भ्रश्यमानधातुगुणं वायुधातुप्रायं क्रमेण जीर्ण उच्यते आवर्षशतम्। वर्षशतं खल्वायुषः प्रमाणमस्मिन् काले। सन्ति च पुनरधिकोनवर्षशतजीविनोऽपि मनुष्याः। तेषां विकृतिवर्जैः प्रकृत्यादिबलविशेषैरायुषो लक्षणतश्च प्रमाणमुपलभ्य वयसस्त्रित्वं विभजेत्। एवं प्रकृत्यादीनां विकृतिवर्जानां भावानां प्रवरमध्यावरविभागेन बलविशेषं विभजेत्। विकृतिबलत्रैविध्येन तु दोषबलं त्रिविधमनुमीयते। ततो भैषज्यस्य तीक्ष्णमृदुमध्यविभागेन त्रैविध्यं विभज्य यथादोषं भैषज्यमवचारयेदिति। आयुषः प्रमाणज्ञानहेतोः पुनरिन्द्रियेषु जातिसूत्रीये च लक्षणान्युपदेक्ष्यन्ते।